ओंकार बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मुख्यदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदम् मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणि सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराण दशमस्कन्ध नवतितमोऽध्यायः। भगवान श्रीकृष्णंकर लीला विहार वर्णना। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। श्रीशुकोवाच सुखं सौपूज्यां निवसन् द्वारकायां श्रियः पतिः सर्वसम्पत्समृद्धायां जुष्टायां वृष्णिपुङ्गवैः स्त्रीभिश्चोत्तमवेशाभिर्नवयौवनकान्तिभिः कन्दुकादिभिर्हर्म्येषु क्रीडन्तीभिस्तडिद्युभिः नित्यं सङ्कुलमार्गायां मदच्युद्भिर्मतङ्गकैः मतङ्गजैः स्वलङ्कृतैर्भिरथैश्च कनकजलैः उद्यानपवनाढ्यायां पुष्पितद्रुमराजिषु निर्विशत् भृङ्गविहगैर्नादितायां समन्ततः रेमे 16,000 पत्नीनामेकवल्लभः तावत् विचित्ररूपोऽसौ तद्गृहेषु महर्षिषु प्रोत्फुल्लकल्हार कुमुदां भोजरेणुभिः वासिता वळतोयेषु कुजद्विजकुलेषु च विजहार
विगायाम्भो रदनीषु महोदय कुचकुङ्कुमलिप्ताङ्गः परिरब्धस्तजोषिता उपगीयमानो गन्धर्वैर्मृदङ्गप्रणवानकान् वादयद्भिर्मुदा वीणां श्रुतमागधवन्दिभिः सिच्यमानो च्युतस्ताभिः वसन्तिभिः स्मरेचकैः प्रतिषिञ्चन् विचिक्रीडे जसिभिर्जसराडिव ताक्लिन्नवस्त्रवृतोरुकोचप्रदेशः सिञ्चन्त्योद्धृत्य बृहत्कवरप्रसूना कान्तं स्मरेचक जिहिरसयोपगृह्य जातस्फुरत्स बलसद्वदनाभिरेजु कृष्णस्तु तत्स्तनविसज्जितकुङ्कुमस्रक् क्रीडाभिः सङ्गधृत्कुन्तलवृन्दबन्धः सिञ्चन्मुहुर्जुवतिभिः प्रतिषिच्यमानो प्रेमेकरेणुभिर्वेभपतिः परितः नटानां नर्तकीनां च गीतोपाद्योपजीविनां क्रीडालङ्कारवासांसि कृष्णोदात्तस्य च स्त्रियः कृष्णशैवं विहरतो गताळ्यापेक्षितस्मृतैः निर्मखेळी परिसङ्गैः स्त्रीणां कीलभृताधिया ऊर्जो मुकुन्दकधियो गिरौन्मत्तवज्जडं चिन्तयन्तो रविन्दाख्यं तानि मे गददः शृणु महिष्यौचुः कुररी विलपसित्वं वितनिद्रा न शेषे स्वपीति जगति रात्र्याम् ईश्वरो गुप्तबोध वयमिव सखी कच्चित् गाढनिर्भिन्नचेता नलिननयनो हासो उदारलीलकैतेन नेत्रे निबिडयसि नक्तम् अदृष्टबन्धुः स्त्वं रोच विशिकरुणं बत चक्रवाकी दास्यं गता वयमिवाच्युतपादजस्नां किं वा स्रजं स्पृहयसे कवरेण वोढुं भो भो सदा निष्ठनसे उदन् न लब्धनिद्रो दिगतप्रजागरः किं वा मुकुन्दापहृतात्मलाञ्छन प्राप्तं दशां त्वं जगतो दुरत्यया त्वं चक्षुणा बलवतासि गृहीत इन्दो क्षीणस्तमो न निजदिधितिभिः क्षिणोसि कच्चिन्मुकुन्द गदितानि यथा वयं त्वं विस्मृत्य भोः स्थगितगिरुपलक्ष्यसेन किं त्वा चरितम् अस्माभिर्मलया निळते प्रियं गोविन्दापाङ्गनिर्भिन्ने हृदि अयसि नः स्मरामि मेघश्रीमं स्तमसि द्वैतो जादवेन्द्रस्य नूनं श्रीवत्साङ्कं वयमिव भवान् ध्यायति प्रेमबद्धः अत्युत्कण्ठ सबलहृदयो अस्मद्विधो बाष्पधारा श्रुत्वा श्रुत्वा विसृजसि दुःखदस्तप्रसङ्गः प्रियरामपदानि भाससे मृतसञ्जीविकया नया गिरा करवाणि किमद्यते प्रियं वद मे वल्गितकण्ठकोकिल न चलसि न वदस्युदारबुद्धे क्षितिधर चिन्तयसे महान्तमर्थम् अपि बत वसुदेवनन्दनाङ्घ्रिं वयमिव कामयसे स्तनैर्विधुर्तुमम् शुष्यधृत्ताकर्षिता बत सिन्धुपत्न्या सम्पत्यपास्तकमलस्य इष्टभर्तृ जद्वत् वयं मधुपते प्रणयावलोकमप्राप्तमुष्टहृदया कुरुकर्षिता स्म हंसः स्वागतमाश्रितां पिबपयो बृहङ्गशौरिः कथां दूतं त्वां नु विदाम कच्चिच्चितः
स्वस्तास्तभक्तं पुरा किं वा नश्चलसौहृद स्मरति तं कस्मात् भजामो वयम् क्षुद्राप्रापय कामदं श्रियमृते शैविकनिष्ठस्त्रियाम् इति दृशेन भावेन कृष्णे जोगेश्वरेश्वरे क्रियमाणेन माधव्यो लेभिरे परमां गतिम् श्रुतमात्रोऽपि यः स्त्रीणां प्रसह्याकर्षते मनः उरुगायोरुगीतो वापश्यन्ति नाम कुतः पुनः यः सम्पर्यतरन् प्रेम्णा पादसंवाहनादिभिः जगद्गुरुं भर्तृबुद्ध्या तासां की वर्णते तपः एवं वेदोदितं धर्मम् अनुतिष्ठन् सतां गति गृहं धर्मार्थकामानां मोक्षादर्शयत्पदम् आस्थितस्य परं धर्मं कृष्णस्य गृहमेदिनाम् आसन् 16,000 महिष्यश्च शताधिकम् तासां स्त्रीरत्नभूतानाम् अष्टौजः प्रावृता हृता रुक्मिणी प्रमुखा राजा तत्पुष्टस्तु न पूर्वशः एकैकस्यां 10 कृष्णो द्विजनुदात्मजान् जावत्य आत्मनो भार्या अमोघ गतिरीश्वरः तेषामुद्दामवीर्याणाम् 18 महारथा आसन्नो दारदशसो तेषां नामानि मे शृणु प्रद्युम्नश्च अनिरुद्धश्च दीप्तिमान् भानुरेव च शाम्भो मधुर्बृहद्भानु चित्रभानु नृपोरुणः पुष्करो वेदबाहुश्च श्रुतदेव सुनन्दन चित्रबाहुर्विरूपश्च कविर्न्यग्रोध एव च एतेषामपि राजेन्द्र तनुजानां मधुद्विष प्रद्युम्न आसीत् प्रथमः पितृवत् रुक्मिणीसुतः स रुक्मिणो दुहितरम् उपजेमे महारथ तस्मात् सुतो अनिरुद्धो भुन्नागायुतबलान्वितः स चापि रुक्मिणः पुत्रीं दौहित्रो जगृहे ततः भद्रस्तस्याभवद्रस्तु मौसलात् अवशेषितः प्रतिबाहुरभूतस्मात् सुबाहुस्तस्य चात्मज सुबाहो शान्तसेनोऽभूत् सुशयनस्तु तत्सुतः न ह्येतस्मिन् कुले जाता अधुना बहु प्रजा अल्पायुषो अल्पविद्याश्च अब्रह्मण्याश्च जज्ञिरे जदुवंशप्रसूतानां पुंसां विख्यातकर्मणां संख्या न शक्यते कर्तुम् अपि वर्षायतैर्नृप 30,00,00,000 अष्टाशीति च आसन् जदुकुलाचार्या कुमाराणाम् इति स्मृतम् संख्यानं जातवानां कः करिष्यति महात्मनां यत्रायुत नामयुत लक्ष्यणास्ते स्वाहुकः देवासुरः वहता दैत्ययादेषु दारुणा ते चोत्पन्ना मनुष्येषु प्रजादृक्ता बवाधुरे तन्निग्रहाय हरिणा प्रोक्तदेवा जदो कुले अवतीर्णः कुलशतं तेषामेकाधिकं नृप तेषां प्रमाणं भगवान् प्रभुत्वेन भवद्हरिः ये चानुवर्तिनस्तस्य बभ्रुधु सर्वजादवः सज्जासनाटनालाप क्रीडास्नानादिकर्मसु न विदुः सन्तमात्मानं वृष्णय कृष्णचेतसः तीर्थं चक्रे नृपो जदजनिजगसु स्वशरीत्पादशौचं विद्युत्स्निग्धा स्वरूपं जजुरजितपरा श्रीजदर्थेन दत्नः
जन्नामा मङ्गलब्धं शतमथ गदितं यत्कृतो गोत्रधर्मः कृष्णश्चैतन्यचित्रं क्षितिभरहरणं कालचक्रायुधस्य जयति जननी वासो देवकी जन्मबादो यदुपरवर्षस्वजैर्वीरस्य न धर्मं स्थिरतरवृजिनग्नः सुस्मितश्रीमुखेन व्रजपुरवनितानां वर्धयन् कामदेवम् इत्थं परस्य निजवर्त्मनि रक्षयात्त लीलातनस्तदनुरूप विडम्बनानि कर्माणि कर्मकषणानि यदुत्तमस्य श्रूयात्ममुस्य पदयोरनुवृत्तिमिच्छन् मर्त्यस्ते यानोऽसवं मेधितया मुकुन्द श्रीमत्कथाश्रवणकीर्तनचिन्तयति तद्धाम दुष्टरकृतान्त जवापवर्गं ग्रामात् वनं क्षितिभुजपि जजुर्जदर्थाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशसहस्र्यां परमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रीकृष्णचरितानुवर्णनं नाम 90तमोऽध्यायः इति दशमस्कन्धोत्तरार्धः सम्पूर्णः। हरिः ओं तत्सत्। हरिः ओं तत्सत्। हरिः ओं तत्सत्। श्रीकृष्णार्पणमस्तु। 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 भीमस्यापि रणे भङ्गो गुणे अपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषः न विद्यते।